योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनः शक्रो ग्रहपीडां व्यपोहतु मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूताम् अग्निपीडां व्यपोहतु यः कर्मसाक्षी जगतां धर्मो महिषवाहनः यमश्चन्द्रोपरागोत्तां ग्रहपीडां व्यपोहतु रक्षो गणाधिपः साक्षी नीलाञ्जनसमप्रभः खड्गहस्तो निरृतुश्च ग्रहपीडां व्यपोहतु नागपासधरो देवः सदा मकरवाहनः सजलाधिपतिर्देवो ग्रहपीडां व्यपोहतु प्राणरूपो हि लोकानां साक्षात् कृष्णमृगप्रियः वायुश्च चन्द्रोपरागोत्तां ग्रहपीडां व्यपोहतु योऽसौ निधिपतिर्देवः खड्गशूलगदाधरः चन्द्रोपरागकलुषं धनदो मे व्यपोहतु योऽसा बिन्धुधरो देवः पिनाकी वृषवाहनः चन्द्रोपरागपापानि सनाशयतु शङ्करः त्रैलोक्ये यानि भूतानि स्थावराणि चराणि च ब्रह्मविष्णुर्गरुडाश्च दहन्तु मम पातकम्।